सज्जना नीरद क्षीरक विवेकी निर्णायक महानुभाव प्रतियोगी प्रियांशा प्रतियोगी प्रतिभागिना अहम कुमारी रीतिका द्वादश कक्षाया छात्र अटल उत्कृष्ट राजकीय उच्चतम माध्यमिक विद्यालय जिव्याकोधार्ता उत्तराखण्डस्य संस्कृत अकादम्या आयोजिता वरिष्ठवर्गे वाद विवाद प्रतियोगितायां समग्र देशस्य विकासाय समान नागरिक संहिता अनिवार्या इति विषये पक्षे स्वविचारं वक्तुं कामोऽस्मि। भारतस्य नागरिकाणां हेतु सामाजिक विषये एकरूपतायै प्रस्तावितम् अध्यादेशः अस्ति समान नागरिक संहिता, येन सर्वे धर्मानुरागिणां कृतेया धर्मावलम्बिनाय पाणिग्रह संस्कार तलाक धरोहर प्रथा दत्तक पुत्राय समान रूप स्यु अर्थात विभिन्न धर्माणां भिन्न भिन्न समान नागरिक संहिता न भव सा अस्ति मूल भावना समान नागरिक संहिताया एषा संहिता व्यक्तिगत धर्मस्य संहिता उपरि भवति। समान नागरिक संहिता किमस्ति महोदय? भारतीय संविधानस्य 44 वर्णिता अस्ति यत् उक्तं राज्य भारतस्य समस्त क्षेत्रे नागरिकेभ्यः एक समान नागरिक संहिता प्राप्ताय प्रयत्नरता भविष्यति। समान नागरिक संहिता आवश्यकता किमर्थं महोदय? राष्ट्रीय अखंडता लैंगिकं न्यायं च वर्धनाय आवश्यकम् अस्ति समान नागरिक संहिता। महोदय, विभिन्न धर्मेषु भिन्न मतः अस्ति। स्त्री पुरुषाणां मध्ये तं भेदं दूरीकरणाय आवश्यकम् अस्ति समान नागरिक संहिता। महोदय, भारते व्यक्तिगत धार्मिक संहिता परिचयं निर्धारितं करोति, तं निवारणाय आवश्यकम् अस्ति समान नागरिक संहिता। महोदय, भारत संघे राष्ट्रे विभिन्न धर्मावलम्बन निवसन्ति, तेषाम् आहार व्यवहार शिष्टाचार परिहार शिक्षाम् अपि सर्वधर्मानुसारेण अस्ति, येन वयं पश्यामः विभिन्नतायाम् एकता अस्माकं राष्ट्रस्य परिचयम् अस्ति। तदा आधुनिक समये विश्वस्य देशेषु विकासे अग्रे सन्ति, कारणं तत्र समान नागरिक संहिता अस्ति। तदा अस्माकं राष्ट्रः तं राष्ट्रस्य समीपं नास्ति। अतः अधुना आवश्यकम् अस्ति समान नागरिक संहिता। समान नागरिक संहिता कानि लाभानि? महोदय, समान नागरिक संहिता सर्वे नागरिकाणां मध्ये एकरूपतायै परिचयं स्वावलम्बनं च भावना जायते। महोदय, राष्ट्र एकतां धर्मनिरपेक्षता च वर्धयति। महोदय, कानूनी प्रणाली सरलीकरणं युक्तीकरणं भविष्यति। महोदय, समाजे प्राचीन प्रथायाः समाप्तं भविष्यति, यथा बहुविवाह त्रितलाक बाल विवाह इत्यादि। धर्मान्तरे नियन्त्रणं भविष्यति च निरुद्धं भविष्यति। महोदय, अस्माकं राष्ट्रे विभिन्न मतानुरागी जनाः स्वमतानुसारेण सांस्कृतिकं प्रथान् पालनं कुर्वन्ति, येन कारणेन मतानुरागी जनाः मध्ये मतभेदं द्वेषं भवन्ति, जनाभावना आहतं भवति। सर्वकारः राष्ट्रस्य विकासाय यत् किमपि कर्तुम् इच्छन्ति तत् न कर्तुं शक्नुवन्ति। अतः श्रीमन्तः अधुना विकसित राष्ट्रे यदि वयं पश्यामः तर्हि वयं राष्ट्रीयजनाः तत्तुल्यं न सन्ति। कारणमस्ति एकरूपतायाः समानतायाः समान नागरिक संहितायाः। अतः
आवश्यकम् अस्ति समान नागरिक संहिता जयतु भारतं जयतु संस्कृतं जयतु उत्तराखण्डम्। सज्जना निरक्षर विवेकी निर्णायक महानुभाव प्रियांश प्रतियोगी प्रतिभागिना। अहं कुमारी गौरी एकादश कक्षाया छात्रा अटल उत्कृष्ट राजकीय उच्चतम माध्यमिक विद्यालय जिब्या कोटधारतः उत्तराखंड संस्कृत अकादम्या आयोजिता वरिष्ठ वर्गे वाद विवाद प्रतियोगितायां समग्र देशस्य विकासाय समान नागरिक संहिता अनिवार्य इति विषये विपक्षे स्वविचारं वक्तुं कामोऽस्मि। महोदय, समान नागरिक संहिता विषये मम पक्षी यत् किमपि उक्तवान् तत् सत्यम् अहमपि स्वीकरोमि जानामि, परञ्च प्रश्नम् अस्ति कि यस्मिन् देशे समान नागरिक संहिता नास्ति सः देशः विकासशीलः नास्ति किम्? महोदय, अधुना विधि आयोगे एकः परामर्शपत्रं निष्कासितं केन्द्र सर्वकारं प्रति उक्तं वर्तमान समये समान नागरिक संहितायाः आवश्यकं न च अवांछनीयम्। आयोगस्य मतम् अस्ति कि समस्यायाः समाधानं समान नागरिक संहिता नास्ति अपितु व्यक्तिगत विधि प्रक्रियान् संहिताबद्धं करणम् आवश्यकमेव। पूर्वाग्रह रूढ़िवादी तथ्यं प्रत्यक्षम् आगन्तुं शक्नोति। समान नागरिक संहितायाः आवश्यकता नास्ति। महोदय, मम पक्षी वदति कि राष्ट्रीय अखंडता लैंगिकं न्यायं च वर्धनाय आवश्यकी अस्ति समान नागरिक संहितायाः। अहं पृच्छामि अधुना एव कथम् आवश्यकी संहिता? इतः पूर्वं देशः खण्डम् अभवत् किम्? देशे जनाः परस्परं समरसताभावेन न्यायपूर्णेन न मिलितं किम्? श्रीमन्तः समान नागरिक संहितायै मम पक्षी बहूनि लाभानि उक्तं, परञ्च अहम् अवबोधयामि कि लाभानि किमपि नास्ति अपितु हानिः भविष्यति। कथं? तर्हि शृण्वन्तु महोदय। समान नागरिक संहितायै व्यक्तिगत धर्मस्यावलम्बिनां जनानां धार्मिक हननं भविष्यति। राष्ट्रे एकतायां मध्ये जनानां विद्वेषः भविष्यति। विभिन्न समुदायानां मध्ये विचारं स्थापनं करणं जटिलं कार्यं भविष्यति। समान नागरिक संहितायाः राष्ट्रे अल्पसंख्यक जनाः असंतुष्टाः भविष्यन्ति। येन राष्ट्रे विभिन्न समस्या भविष्यति। विभिन्न धर्मेषु या परंपरा नीता अस्ति सा नष्टा भविष्यति। कस्यापि राष्ट्रस्य परिचयं तस्मिन् देशे विद्यमाना संस्कृति धार्मिक परिवेशः इत्यादि भवति, परञ्च समान नागरिक संहितायां सर्वं समाप्तं भविष्यति। विवाहे कृते धार्मिक परंपरायाः लुप्तं भविष्यति। उत्तराधिकारे दत्तकपुत्रे भरणपोषणे सर्वे धर्मे नियमाः सन्ति तं नष्टं कृत्वा समान संहिता सम्यक् नास्ति। महोदय, भारतस्य विभिन्नतायाम् एकता एव विश्वे अस्य राष्ट्रस्य विशेषता अस्ति। अस्माकम् आहार परिहार विहार शिक्षा व्यवस्था धर्मानुसारेण भिन्ना अस्ति, परञ्च राष्ट्रस्य विकासे कुत्रापि समस्या नास्ति अपितु जनाः भिन्न भिन्न मतानुसारेण अचनेन वन्दनेन कार्येण राष्ट्रनिर्माणे स्वयोगदानं दत्तवन्तः। यथा नदे विभिन्नमार्गेभ्यः प्रवह्यमानं भवति, परञ्च अन्ते समुद्रे मिलित्वा एकं भवति। अतः महोदय, समान नागरिक संहिता अनिवार्य नास्ति नास्ति नास्ति। अन्ते एकं वाक्यम् उक्त्वा विरमामि। देशो अस्ति सुरम्योऽयं सर्वदा आनन्ददायकः
संस्कृतिराजतेयस्य सर्वधर्मसमन्विता जयतु भारतं जयतु संस्कृतं जयतु उत्तराखण्डं धन्यवाद।